श्री स्वामी समर्थ गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरां गुरुसाक्षात् परब्रह्म तस्मै गुरुवे नमा श्रीपादराजं शरणं प्रबध्ये श्रीपादवल्लभ दिगंबरा।, दिगंबरा, श्री पाद वल्लब दिगंबरा। श्रद्धेने मंत्राचा जप केला असता थक्क करणाऱ्या अनुभवी येतात पूर्वजन्मीच्या त्रासापासून संरक्षण नाम जपाच्या शक्तीतून स्वतःभोवती संरक्षण कवच निर्मिती मृत्यूलोकात अडकलेल्या पूर्वजांना गती त्यामुळे कुटुंबियाची पितृ ऋणातून मुक्तता श्री स्वामी समर्थ ओम त्र्यंबकम यजामहेम सुगन्धिपृष्टिवर्धनम् उर्वारुकमिं बन्धनं मृत्युमुक्षीयमामृतां ॐ भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ श्रीचैतन्यगोरक्षाय नमः नमो स्वामी राजवं दत्तावतारं श्रीविष्णुब्रह्म शिवशक्तिरूपं ब्रह्मस्वरूपाय करुणाकराय स्वामी समर्था नमो नमस्ते हे स्वामी दत्तात्रेय हे कृपाला मला ध्यानमूर्ति दीसुदेई कुठे जाय मजी मने बाल तैसा समर्था तुमा तुम्हारा हो जीव तैस् आकाशात पतितम तोयम यता गच्छतिम सागरम सर्वदेव नमस्कारम केशवम प्रतिगच्छति ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृश्यं तत्त्वमस्यादिलक्ष्यं एकं नित्यं विमलाचलं सर्वती साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुतनमामि काशाय वस्त्रं करदण्डधारिणं कमण्डलुपद्मकरेण शङ्खं चक्रगदाभूषिताभूषणाडं श्रीपादराजं शरणं प्रबधे कृते जनार्दनो त्रेताय रघुनन्दन द्वापरे रामकृष्ण कलो श्रीपाद श्रीवल्लभ ॐ त्रिगुणात्मके नमः ॐ निर्गुणाय नमः ॐ सर्वज्ञाय नमः ॐ हृदयनिधने नमः ॐ कमलनेत्राय नमः ॐ गुणवयाय नमः ॐ जनेश्वराय नमः ॐ मकाराय नमः आकाशात् पतितं तोयं यतः गच्छति सागरं सर्वदेव नमस्कारं केशवं प्रति गच्छति यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनशान्ति प्रदक्षिणा पदे पदे यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनशान्ति प्रदक्षिणा पदे पदे ॐ श्री स्वामी समर्थ ॐ श्री स्वामी समर्थ ॐ श्री गुरवे नमः ॐ श्री गुरवे नमः